ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 24 श्लोका 6। अधीतेषु श्रेष्ठं किम्? अधीतेषु श्रेष्ठं किम्? इति परिपृष्टे अथ तनये अधीतेषु श्रेष्ठं किमिति परिपृष्ठेत तनये। अधीतेषु श्रेष्ठं किमिति परिपृष्ठेथ तनये। भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः। भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः। भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः। अधीतेषु श्रेष्ठं किमिति परिपृष्ठेथ तनये। भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः। अधीतेषु श्रेष्ठं किमिति परिपृष्ठेथ तनये। भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः। गुरुभ्यः रोषित्वा सहजमतिः अस्य इति अभिविदन्। गुरुभ्यो रोषित्वा सहजमतिरस्येऽभिविदन्। गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन्। वधोपायान् अस्मिन् व्यतनुत भवत्पादशरणे। वधोपायानस्मिन् व्यतनुत भवत्पादशरणे। वधोपायानस्मिन् व्यतनुत भवत्पादशरणे। गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन्। वधोपायानस्मिन् व्यतनुत भवत्पादशरणे। गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन्। वधोपायानस्मिन् व्यतनुत भवत्पादशरणे। अधीतेषु श्रेष्ठं किमिति परिपृष्ठेथ तनये। भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः। गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन्। वधोपायानस्मिन् व्यतनुत भवत्पादशरणे। अधीतेषु श्रेष्ठं किमिति परिपृष्ठेथ तनये। भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः। गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन्। वधोपायानस्मिन् व्यतनुत भवत्पादशरणे। अधीतेषु श्रेष्ठं किमिति परिपृष्ठेथ तनये। भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः। गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन्। वधोपायानस्मिन् व्यतनुत भवत्पादशरणे। अधीतेषु श्रेष्ठं किमिति परिपृष्ठेथ तनये। भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः। गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन्। वधोपायानस्मिन् व्यतनुत भवत्पादशरणे।